कालेयायिते च प्रोक्ताः प्रत्यनीकाः विर्भुजाम् महौजसश्चोत्पत्यैव महासाहसेनस्तथा सकलेशस्य च हरेस्तेजसाहतविक्रमाः विलेशया इव सदा विवरे निवसन्ति हि ये वै वाग्भिः सरमया शक्रदूत्या निरन्तरम् मन्त्रवर्णाभिरसुरास्ताडिता बिभ्यति स्म ततोऽप्यधस्तात्पाताले नागलोकाधिपालकाः वासुके प्रमुखा शङ्कः कुलिकश्वेत एव च धनञ्जयो महाशङ्को धृतराष्ट्रस्तथैव च शङ्खचूडः कम्बलाश्वतरो देवोपदत्तकः महामर्षा महाभोगा निवसन्ति विशोल्बनाः पञ्चमस्तकवन्तश्च फना सप्तकभूषिताः केचिद्दशफना केचिच्छतशीर्षास्तथा परे सहस्रशिरसः केऽपि रोचिष्णुमणिधारकाः पातालरन्ध्रतिमिरन् इकरं स्वमरीचिभिः विधमन्ति च देवर्षे सदा सञ्जातमन्यवः अस्य मूलप्रदेशे हि त्रिंशत्सहस्रकेन्तरे योजनै परिसङ्ख्याते नामसि भगवत्कला अनन्ताख्या समस्ते हि सर्वदेव प्रपूजिता अहमित्यभिमानस्य लक्षणं यं प्रचक्षते सङ्कर्षणं सात्वतीयाः कर्षणं द्रष्टुदृश्यतौ दृश्ययोः इदं भूमण्डलं यस्य सहस्रशिरसप्रभोः अनन्तमूर्ते शेषस्य ध्रियमाणं च शीर्षके पृथ्वी गोलमशेषं हि सिद्धार्थ इव लक्ष्यते यस्य कालेन देवस्य सञ्चिहीर्षो समं विभोः पराचरं भ्रुवोरन्तर्विवरादुदपद्यतः साङ्कर्षणो नाम रुद्रो व्यूहैकादशशोभितः त्रिलोचनश्च त्रिशिकं शूलमुत्तं भयं स्वयम् उदयिष्टन्महासत्त्वो महाभूतक्षयङ्करः यस्याङ्घ्रिकमलद्वन्द्व दशोनाच्छनकमण्डले विराजन्मणिबिम्बेषु महाहिपतयोनिशम् एकान्तभक्ति योगेन सहसात्वतपुङ्गवैः प्रणमन्तस्वमूर्ध्नाते स्वमुखानि समीक्षते स्फुरत्कुण्डलमाणिक्यप्रभामण्डलभाञ्जति यपि सुकपोलाणि चारुणि गण्डस् स्थलद्युमन्ति च नागराजकुमार्योऽपि चार्वङ्गविलसत्विषः
विशदैर्विपुलैस्तद्वधवलैः सुभगैस्तथा रुचिरैर्भुजदण्डैश्च शोभमाना इतस्ततः चन्दना गुरुकाश्मीर पङ्कलेपेन भूमिता तदभिमर्ष सञ्जात कामावेश समायुताः ललितस्मित संयुक्ताः सव्रीढं लोकयन्ति च अनुरागमदोन्मत्त विघूर्णारुणलोचनं करुणावलोकनेत्रं च आशासानास्तथाशिषः सोऽनन्तो भगवान् देवोऽनन्तस्तत्त्वा महाशयः अनन्तगुणवार्धिश्च आदिदेवो महाद्युतिः संहृतामर्षरोषाधिवेगो लोकशुभाय च आस्ते महासत्त्वनिधिः सर्वदेवप्रपूजितः ध्यायमान सुरैसिद्धैरसुरैश्चोर गैस्तथा विद्याधरैश्च गन्धर्वैर्मुनिसङ्घैश्च नित्यशः अनारतमदोन्मत्तलोकविह्वललोचनः वाक्यामृतेन विबुधान् स्वपार्षदगणानपि आप्यायमानस विभुर्वैजयन्तीं स्रजं दधत् अम्लानाभीन वै स्वच्छैः स्थूलसीदलसञ्चयैः माद्यन्मधुकरव्रातघोषश्रीसंयुतां सदा नीलवासा देवदेव एककुण्डलभूषितः कलस्य ककुदीन्यस्तत्सुपीवरभुजो व्ययः महेन्द्रो काञ्चनीं यद्धवत्रां च पतङ्गव उदारलीलो देवेशो वर्णितसात्वतर्षभैः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् अष्टमस्कन्धे तलातलादिलोकवर्णनेनन्तवर्णनं नाम विंशोऽध्यायः।